गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदंष्ट्रो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमप्रमोद आनन्दो सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुः लम्बकर्णो महाबलः नन्दनो लम्पटो भीमः मेघनाथो गणञ्जयः विनायको विरूपाक्षो धीरः शूरो वरप्रदः महागणपतिर्बुद्धिप्रियो क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्षः उमापुत्रो घनाशनः कुमारगुरुर्ईशानपुत्रो मूषकवाहनः सिद्धिप्रदः सिद्धिपतिः सिद्धिविनायकः विघ्नोत्तुङ्गभुजो सिंहवाहनो मोहिनीप्रियः कटिकण्ठो राजपुत्रः शकलः संमितामितः कूष्माण्डगणसम्भूतः दुर्जयो धूर्जयो जयः भूपतिर्भुवनेशश्च भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखः विश्वरूपो निधिर्भृणिः कविः कवीनामृषभो ब्रह्मण्यो ब्रह्मणस्पतिः ज्येष्ठराजो निधिपतिः निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलपूषदन्तभित् उमाङ्गकेलिकुतुकी मुक्तिदः कुलपालकः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सज्जो जातः स्वर्णभुजः मेखली दुर्निमित्तहृत् दुःस्वप्नहृत्प्रहसनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खड्गधरो खण्डेन्दुकृतशेखरः चित्राङ्कस्यामदशनो फालचन्द्रश्चतुर्भुजः योगाधिपस्थारकस्तः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गणपतिः ध्वजी देवदेवस्मर प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नबलाहकः वराहवदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिधरो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपघ्नः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः उमाङ्गमलजो गौरी तेजो भूस्वर्धुनीभवः यज्ञकायो महानादो गिरिवर्ष्मा शुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्मा मूर्धा ककुप्थृतिः ब्रह्माण्डकुम्भचिद्व्योमा फालः सच्चशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसो मदृक् गिरीन्द्रैकरदो धर्मः धर्मिष्ठो समबृंहितः ग्रहर्ष्यदशनो वाणी जिह्वो वासवनासिकः कुलाचलांसः सोमार्कघण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकः तारकानकः भ्रूमध्यसंस्थितकरो ब्रह्मविद्यामतोत्कटः व्योमनाभः श्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्तयक्षगन्धर्वरक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरूदग्रजानुकः पातालजङ्घो मुनिपत्कालाङ्गुष्टः त्रयीतनुः ज्योतिर्मण्डललाङ्गूलः हृदयालाननिश्चलः हृत्पद्मकर्णिकाशायी वियत्केलिसरोरुहः सद्भक्तध्याननिगळः पूजावारिनिवारितः प्रतापी काश्यपसुतः गणपो विटपीबली यशस्वी धार्मिकः सोजाः प्रमदा प्रमथेश्वरः चिन्तामणिद्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः
तीव्रो शिरोधृतपदः ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीः भोगदाभूषितासनः सकामदायिनी पीठः स्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नः सत्यान्नित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्फसंवृत्तपार्ष्णिकः पीनजङ्घश्लिष्टजानुः स्थूलरूपोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षो बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्टो लम्बनासिकः भग्नवामरदस्तुङ्गा दक्षिणदन्तो महाहनुः ह्रस्वनेत्रत्रयशूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्रः सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरीयकः रक्तो रक्ताम्बरधरो रक्तमाल्यविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्लोष्टपल्लवः श्वेतश्वेताम्बरधरो श्वेतमाल्यविभूषणः श्वेतातपत्ररुचिरः श्वेतचामरवीजितः सर्वावयसम्पूर्णा सर्वलक्षणलक्षितः सर्वाभरणभूषाढ्या सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्या सर्वकारणकारणः सर्वदैककरशाङ्गी बीजपूरगदाधरः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पासीधृतोत्पलशाली मञ्जरीभृतुः स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधूतारिसमूहकः मातुलुङ्गधरः चूतकलिकाभृत्कुठारवान् पुष्करस्थः स्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरीनाथः विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोहरः रमा रमेश पूर्वाङ्गः दक्षिणो उमामेश्वरः महीवराह वामाङ्गो रतिकन्दर्पपश्चिमः आमोदमोदजननः सप्रमोदः प्रमोदनः समेधितसमृद्धश्रीः बुद्धिसिद्धिप्रवर्तकः दत्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावच्याश्रिताङ्घ्रिः कृत्तवैमुख्यदुर्मुखः विघ्नसम्पल्लतोपघ्नः सदो निद्रमदद्रवः विघ्नकृन्निघ्नचरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालनैकदृत् मोहिनी मोहनो भोगदायिनी कान्तिमण्डितः कामिनी कान्तवक्त्रा श्रीरधिष्ठितवसुन्धरः वसुन्धरा मनोमोदा महाशङ्खनिधिप्रभुः नमद्वसुमती मौली महापद्मनिधिप्रभुः सर्वसद्गुरुसंसेव्या शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रशिखपवननन्दनः उग्रः प्रत्यग्रनयनो दिव्यास्त्राणाम् प्रयोगवान् ऐरावतादिसर्वाशा वारणावरणप्रियः वज्राद्यस्त्रपरिवारो विजयो विजयावहः अजितार्चितपादाब्जः नित्यावतंसितः विलासिनी कृतोल्लासा शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः सुमङ्गलः इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति निषेवितः शुभगा संसृतपदः ललिता ललिताश्रयः कामिनी कामनः कामा मानिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दनः श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरेश्वरः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्रीमुद्रितपादाब्जः हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राणः स्वाहा शक्तिः सकीलकः
अमृताब्धिकृतावासः मदघूर्णितलोचनः उच्छिष्टगण उच्छिष्टगणेशो गणनायकः सार्वकालिकसंसिद्धिः नित्यशैव दिगम्बरः अनपायो अनन्तदृष्टिः अप्रमेयो जरामरः अनाविलो प्रतिरधः अच्युतो अमृताक्षरः अप्रतर्क्योक्षयो जय्यो अनाधश्च अनामयः अमोघसिद्धिरद्वैतः अघोरो प्रतिमाननः अनाकारोऽभिभूम्यग्नि बलघ्नो व्यक्तलक्षणः आधारपीठ आधाराधेयवर्जितः आघुवाहनकेताश पूरकाघुमहारणः इक्षुसागरमध्यस्थः इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीः इक्षुचापनिषेवितः इन्द्रगोपसमानश्रीः इन्द्रनीलसमज्जुतिः इन्दीवरदलश्यामः इन्दुमण्डलनिर्मलः इन्द्रप्रिय इडाभागा इडाधाम्नेन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानसुत ईशणत्रयकल्पान्तः ईहामात्रविवर्जितः उपेन्द्र उडुभृन्मौलिः उडेरकबलिप्रियः उन्नतासन उत्तुंगा उदरस्त्रिदशाग्रणीः ऊर्ध्वसानुज्वलतनुः ऊहापोहादुरासदः ऋग्यजुस्सामसम्भूतः बुद्धिसिद्धिप्रवर्तकः ऋजुचित्तैकसुलभः ऋणत्रयविमोचनः स्वभक्तविघ्ननाशश्च सुरद्विक्षक्तिलोपकृत् विमुखार्चनलुप्तश्रीः लूताविस्फोटनाशनः एकारपीठमध्यस्थः एकपादकृतासनः येजिताखिलदैत्यश्रीः येजिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्य ऐहिकामुष्मिकप्रदः ऐरम्मदसमोन्मेष ऐरावतनिभाननः ओङ्कारवाच्य ओङ्कार ओजस्वानोषधीपतिः औदार्यनिधिरौध्यच्च दुर्य औन्नच्च विग्रहः सुरानागानामङ्कुशश्च सुरविद्विषदङ्कुशः अस्समस्तविसर्गान्तापादेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बकोरकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कधकः कटिसूत्रभृत् खर्वः खड्गप्रियः खड्गी खातान्तस्तः खदिर्मलः खर्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गणाढ्यो गहनो गम्यो गज्जपज्जसुधार्णवः गज्जगानप्रियो गर्जः गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यः गुहागमनिरूपितः गुहाशयो गुहाब्धिस्तो गुरुगम्यो गुरोर्गुरुः घण्टाघर्षरिकामाली घटकुम्भो घटोदरः चण्डश्चण्डीश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणि चर्वणलालसः छन्दश्चन्दो वपुश्चन्द दुर्लक्ष्यः छन्दविग्रहः जगद्योनिर्जगत्साक्षी जगदीशो जगन्मयः जपो जपपरो जप्यो जिह्वा सिंहासनप्रभुः झुलज्ज्वल्लोलसद्दाना झुङ्कारी भ्रमराकुलः टङ्कारस्फारसंव्रावानुकारी मणिनूपुरः तापत्रयनिवारी च सर्वमन्त्रैकसिद्धिदः डिण्डिमुण्डो दाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको डुण्डिविनायकः तत्त्वानाम् परमस्तत्त्वज्ञेयो तत्त्वनिरूपितः तारकान्तरसंस्थानास्थारकस्थारकान्तकः स्थाणुः स्थाणुप्रियः स्थाता स्थावरो जङ्गमो जगत् दक्षयज्ञप्रमथनो दाता दानवमोहनः दयावान् दिव्यविभवो दण्डहृद्दण्डनायकः
దంతప్రభిన్నాభ్రమాలో దైత్యవారణదారణః దౌష్ట్రాలగ్నదిపఘటో దేవార్ధనృగజాగృతిః ధనధాన్యపతిర్ధన్యో ధనదో ధరణీధరः ధ్యానైకప్రకటో ధ్యేయः ధ్యానో ధ్యానపరాయణः నంద్యో నందిప్రియో నాదో నాదమధ్యప్రతిష్ఠితः నిష్కళో నిర్మలో నిత్యో నిత్యానిత్యో నిరామయः పరం వ్యోమ పరం ధామ పరమాత్మా పరం పదః పరాత్పరః పశుపతిః పూర్ణమోదకసారవాన్ పూర్ణానందః పరానందః పురాణపురుషోత్తమः పద్మప్రసన్ననయనో ప్రణతా జ్ఞానమోచనः ప్రమాణప్రత్యయాతీతः ప్రణతార్తినివారణः ఫలహస్తః ఫణిపతిః ఫేత్కారఫణితప్రియः బాణార్చితాంఘ్రియుగళో బాణకేళికుతూహలీ బ్రహ్మా బ్రహ్మార్చితపదో బ్రహ్మచారీ బృహస్పతిః బృహత్తమో బ్రహ్మపరో బ్రహ్మణ్యో బ్రహ్మవిత్ప్రియः బృహన్నాదాగ్రచిత్కారో బ్రహ్మాండావళిమేఖలः భ్రూక్షేపదత్తలక్ష్మీకः భర్గో భద్రో భయాపహः భగవాన్ భక్తిసులభో భూతిదో భూతిభూషణः భవ్యో భూతాలయో భోగదాతా భ్రూమధ్యగోచరः మంత్రో మంత్రపతిర్మంత్రీ మదమత్తమనోరమः మేఘలావాన్ మందగతిः మతిమత్కమలేక్షణः మహాబలో మహావీరో మహాప్రాణో మహామనాః యజ్ఞో యజ్ఞపతిర్యజ్ఞగోప్తా యజ్ఞఫలప్రదः యశస్కరో యోగగమ్యో యాజ్ఞికో యాజకప్రియः రసో రసప్రియో రస్యో రంజకో రావణార్చితः రక్షో రక్షాకరో రత్నగర్భో రాజ్యసుఖప్రదः లక్షో లక్ష్యప్రదో లక్ష్యో లయస్థో లడ్డుకప్రియः లాస్యప్రియో లాస్యపదో లాభక్రుల్లోలవిశ్రుతः వరేణ్యో వహ్నివదనో వంజ్యో వేదాంతగోచరः వికర్తా విశ్వతశ్చక్షుః విధాతా విశ్వతోముఖः వామదేవో విశ్వనేతా వజ్రీ వజ్రనివారణः విశ్వబంధన విశ్వంభాధారో విశ్వామరప్రభుః శబ్దబ్రహ్మ శమప్రాప్యः శంభుశక్తిగణేశ్వరः శాస్తా శిఖాగ్రనిలయः శరణ్యः శిఖరీశ్వరः షడ్ఋతు కుసుమస్వగ్రీ షడాధారः షడక్షరः సంసారవైద్య సర్వజ్ఞः సర్వభేషజ భేషజः సృష్టిస్థితిలయ క్రీడా సురకుంజరభేదనः సింధూరిత మహాకుంభः సదస్సద్వ్యక్తిదాయకः సాక్షీ సముద్రమదనः స్వసంసేవ్య స్వదక్షిణः స్వతంత్రः సత్య సంకల్ప సామగానరతः సుఖీ హంసో హస్తి పిశాచీశో హవనో హవ్యకవ్యభుక్ హవ్యో హుత ప్రియో హర్షో హృల్లేఖా మంత్రమధ్యగః క్షేత్రాధిపః క్షమాభర్త క్షమాపరపరాయణः క్షిప్రక్షేమకరో క్షేమానందో క్షోణిసురద్రుమः ధర్మప్రదోర్థదః కామదాతా సౌభాగ్యవర్ధనः విద్యాప్రదో విభవదో భుక్తిముక్తిఫలప్రదः అభిరూప్యకరో వీరः శ్రీపదో విజయప్రదः సర్వవశ్యకరో గర్భదోషఘ్నः పుత్రపౌత్రదः మేధాదः కీర్తిదः శోకహారీ దౌర్భాగ్యనాశనः ప్రతివాదిముఖస్తంభः దుష్టచిత్తప్రసాదనः పరాభిచారశమనः దుఃఖభంజనకారకः లవస్త్రుటిः కళాకాష్టా నిమేషో ఘటిముహూర్తకः ప్రహరశ్చ దివానక్తः అహోరాత్ర అహర్నిశः పక్షో మాస్యోయనో వర్షాः యుహః కల్పో మహాలయः రాశిస్థారాతిథిర్యోగः వారः కరణమంశకः లగ్నో హోరాకాలచక్రో మేరు సప్తర్షయో ధ్రువः రాహుర్మందः కవిర్జీవः బుధో భౌమశశీరవిః కాలः సృష్టిస్థితిర్విశ్వः స్థావరో జంగమో జగత్ భూరభ్యోగ్నిమరుద్యోమా అహంకృతిః ప్రకృతిః పుమాన్ బ్రహ్మా విష్ణుః శివో రుద్రः ఈశశక్తిः సదాశివः
त्रिदशाः पितरः सिद्धा यक्षा रक्षश्च किन्नराः साध्या विद्याधरा भूताः मनुष्याः पशवः खगाः समुद्रा सरितः शैलाः भूतो भव्यो भवोद्भवः सांख्योपातम् जलो योगः पुराणश्च श्रुतिस्मृतिः वेदाङ्गाश्च सदाचारः मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वो काव्यनाटकः वैखानसो भागवतो मानुषः पाञ्चरात्रकः शैवः पाशुपतः कालमुखो भैरवशासनः शाक्तो वैनायकः सौरो जैनधूर्वकसंहितः सदसद्व्यक्त अव्यक्तः सचेतनरचेतनः बन्धो मोक्षः सुखो भोगः योगः सच्च अनुर्महान्। स्वस्ति हुं रूप षड्रूपा खड्गभ्रूवो सुधामयः स्वाहा रूपः श्रौषड्रूपो वौषड्रूपो वषण्मयः ज्ञान विज्ञान आनन्दो बोधः संवित्स्यमो यमः एको एकाक्षरो एक एकाक्षरपरायणः एकाग्रधीरेकवीरः एकानेकस्वरूपभृत् द्विरूपो द्विभुजोऽध्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वातीतः द्वयातिकः त्रिधामा श्रीकरो त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकाधिः त्रिशक्तिशस्त्रिलोचनः चतुर्बाहुश्चतुर्दन्तः चतुरात्मा चतुर्मुखः चतुर्विधोपायकरः चतुर्विधफलप्रदः चतुराननसम्प्रीतः चतुर्वर्णाश्रमाश्रयः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्थी पूजनप्रीतः चतुर्थीतिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्वः पञ्चकृत्यभृत् पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चताळः पञ्चकरः पञ्चप्रणवभावितः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिवात्मकः षट्कोणपीठ षट्चक्रधामा षड्गन्धिभेदकः षडध्वध्वान्तविध्वंसी षडङ्गुळमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मिभयभञ्जनः षट्तर्कदूर षट्कर्मनिरतः षड्रसाश्रियः सप्तपातालचरणः सप्तद्वीपोरुमण्डितः सप्तस्वर्लोकमकुटः सप्त सप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणमण्डितः सप्तच्छन्दोनिधिः सप्तहोता सप्तस्वराश्रयः सप्ताब्धिकेलिकासारा सप्तमातृनिषेवितः सप्तच्छदामोदमदः सप्तच्छन्दोमखप्रियः अष्टमूर्तिः ध्येयमूर्तिः अष्टप्रकृतिकारणः अष्टाङ्गयोगफलभूः अष्टपत्राम्बुजाननः अष्टशक्तिसमृद्धश्रीः अष्टैश्वर्यप्रदायकः अष्टपीठोपपीठश्रीः अष्टमातृसमावृतः अष्टभैरवसंसेव्या अष्टवञ्जोष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिः अष्टद्रव्यहविः प्रियः नवनागासनाध्यासी नवनिज्झनुशासिता नवद्वारघनाधारा नवधारनिकेतनः नरनारायणस्तुच्छो नवदुर्गानिषेवितः नवनाथमहानाथो नवनागविभूषणः नवरत्नविचित्राङ्गः नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशादिरुद्रैस्तु स्तुत एकादशाक्षरः द्वादशोद्दण्डदोर्दण्डः द्वादशाङ्कनिकेतनः त्रयोदशभिधा भिन्ना विश्वे देवाधिदैवतः चतुर्दशेन्द्रप्रभवः
चतुर्दश मनुप्रभुः चतुर्दशादिविद्याढ्यः चतुर्दश जगत्प्रभुः साम पंचदशः पंचदशी सीतांशु निर्मलः षोडशाधारनिलयः षोडश स्वरमातृकः षोडशान्तपदावासः षोडशेन्दुकलात्मकः सप्त सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादश द्वीपपतिः अष्टादश पुराणकृत् अष्टादशौषधिस्रष्टा अष्टादश मनुस्मृतः अष्टादश लिपिव्यष्टि समष्टिज्ञानकोविदः एकविंशः पुमान् एकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेश सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशः चतुस्त्रिंशन्महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिः अष्टत्रिंशत्कलातनुः नमदेकोनपञ्चाशत् मरुद्वर्गनिरर्गलः पञ्चाशदक्षरश्रेणिः पञ्चाशद्रुद्रविग्रहः पञ्चाशद्विष्णुशक्तीशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी श्रीषष्ट्यक्षरसंशयः चतुष्षष्टिर्निर्णेता चतुष्षष्टिकलानिधिः चतुष्षष्टिमहासिद्ध योगिनी वृन्दवन्दितः अष्टषष्टिमहातीर्थक्षेत्रभैरवभावनः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दशतमुखः शतपत्रायते क्षणः शतानीकशतधृति शतधारवरायुधः सहस्रपत्रनिलया सहस्रफणिभूषितः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्या सहस्राक्षबलापहः फणामण्डलसाहस्र फणिराजकृतासनः दशसाहस्रफणिभृत् फणिराजकृतासनः अष्टाशीतिसहस्रौख महर्षिस्तोत्रयन्त्रितः महाकायो महात्मापि चिण्डिलश्चेष्टदोरसः आधारश्च वेदमयो हेरम्बस्कन्दपूर्वजः लक्षाधीशप्रियाधारो लक्षाधारमनोमयः चतुर्लक्षजपप्रीतः चतुर्लक्षप्रकाशितः चतुराशीतिलक्षाणां जीवानां देहसंस्थितः कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः कोटियज्ञप्रमथनः कोटियज्ञफलप्रदः शिवाभवाद्यष्टा कोटिविनायकदुरन्धरः सप्तकोटिमहामन्त्रा मन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणी प्रणतपादुकः अनन्तदेवतासेव्यः अनन्तशुभदायकः अनन्तनामानन्तश्रीः अनन्तानन्तसौख्यदः इति श्रीभविष्योत्तरपुराणे श्रीमहागणाधिपति सहस्रनामस्तोत्रम् सम्पूर्णम्। श्री विघ्नेश्वराष्टोत्तर शतनाम स्तोत्रम्। ओम विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कंदाग्रजो व्यः पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भचिदिन्द्र श्रीप्रदो वाणीप्रदो व्यः सर्वसिद्धिप्रदः सर्वतनयो शर्वरी प्रियः
सर्वात्मः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुच्यो भक्तविघ्नविनाशिनः एकदन्तश्चतुर्बाहुश्चतुर्शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिद्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धा सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिद्विजप्रियोर्वीतभयो गदी चक्रेक्षुचापधृत् श्रीदोज उत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेत्ता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितः श्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यः सुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभेदः श्रीकणो विभुदेश्वरः रमार्चितो विधिर्नागराजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रनीर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्तमूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतन्दोत्सङ्गखेलनोत्सुकमानसः स्वलावण्यसुधासारजितमन्मथविग्रहः समस्तजगदाधारो मायी मूषकवाहनः हृस्तस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुज्जतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामानवाप्नोति सर्वविघ्नैः प्रमुच्यते इति श्रीभविष्योत्तरपुराणे विघ्नेश्वराष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्। सुमुखादि षोडशनामावलिः। ॐ सुमुखाय नमः, ॐ एकदन्ताय नमः, ॐ कपिलाय नमः, ॐ गजकर्णकाय नमः, ॐ लम्बोदराय नमः, ॐ विकटाय नमः, ॐ विघ्नराजाय नमः, ॐ गणाधिपाय नमः, ॐ धूमकेतवे नमः, ॐ गणाध्यक्षाय नमः, ॐ फालचन्द्राय नमः, ॐ गजाननाय नमः, ॐ वक्रतुण्डाय नमः, ॐ शूर्पकर्णाय नमः, ॐ हेरम्बाय नमः, ॐ स्कन्दपूर्वजाय नमः। श्री विघ्नेश्वराष्टोत्तर शतनामावलिः। ॐ विनायकाय नमः, ॐ विघ्नराजाय नमः, ॐ गौरीपुत्राय नमः, ॐ गणेश्वराय नमः, ॐ स्कन्दाग्रजाय नमः, ॐ अव्ययाय नमः, ॐ पूताय नमः, ॐ दक्षाय नमः, ॐ अध्यक्षाय नमः, ॐ द्विजप्रियाय नमः, ॐ अग्निगर्भच्छिदे नमः, ॐ इन्द्रश्रीप्रदाय नमः, ॐ वाणिप्रदाय नमः, ॐ अव्ययाय नमः, ॐ सर्वसिद्धिप्रदाय नमः, ॐ शर्वतनयाय नमः,
ॐ शर्वरीप्रियाय नमः। ॐ सर्वात्मकाय नमः। ॐ सृष्टिकर्त्रे नमः। ॐ देवाय नमः। ॐ अनेकाच्युताय नमः। ॐ शिवाय नमः। ॐ शुद्धाय नमः। ॐ बुद्धिप्रियाय नमः। ॐ शान्ताय नमः। ॐ ब्रह्मचारिणे नमः। ॐ गजाननाय नमः। ॐ द्वैमात्रेयाय नमः। ॐ मुनिस्तुत्याय नमः। ॐ भक्तविघ्नविनाशनाय नमः। ॐ एकदन्ताय नमः। ॐ चतुर्बाहवे नमः। ॐ चतुराय नमः। ॐ शक्तिसंयुताय नमः। ॐ लम्बोदराय नमः। ॐ शूर्पकर्णाय नमः। ॐ हरये नमः। ॐ ब्रह्मविदुत्तमाय नमः। ॐ कालाय नमः। ॐ ग्रहपतये नमः। ॐ कामिने नमः। ॐ सोमसूर्याग्निलोचनाय नमः। ॐ पाशाङ्कुशधराय नमः। ॐ चण्डाय नमः। ॐ गुणातीताय नमः। ॐ निरञ्जनाय नमः। ॐ अकल्मषाय नमः। ॐ स्वयं सिद्धाय नमः। ॐ सिद्धार्चितपदाम्बुजाय नमः। ॐ बीजपूरफलासक्ताय नमः। ॐ वरदाय नमः। ॐ शाश्वताय नमः। ॐ कृतिने नमः। ॐ द्विजप्रियाय नमः। ॐ वीतभयाय नमः। ॐ गदिने नमः। ॐ चक्रिणे नमः। ॐ इक्षुचापधृते नमः। ॐ श्रीदाय नमः। ॐ अजाय नमः। ॐ उत्पलकराय नमः। ॐ श्रीपतये नमः। ॐ स्तुतिहर्षिताय नमः। ॐ कुलाद्रिभेत्रे नमः। ॐ जटिलाय नमः। ॐ कलिकल्मषनाशनाय नमः। ॐ चन्द्रचूडामणये नमः। ॐ कान्ताय नमः। ॐ पापहारिणे नमः। ॐ समाहिताय नमः। ॐ आश्रिताय नमः। ॐ श्रीकराय नमः। ॐ सौम्याय नमः। ॐ भक्तवाञ्छितदायकाय नमः। ॐ शान्ताय नमः। ॐ कैवल्यसुखदाय नमः। ॐ सच्चिदानन्दविग्रहाय नमः। ॐ ज्ञानिने नमः। ॐ दयायुताय नमः। ॐ दान्ताय नमः। ॐ ब्रह्मद्वेषविवर्जिताय नमः। ॐ प्रमत्तदैत्यभयदाय नमः। ॐ श्रीकण्ठाय नमः। ॐ विबुधेश्वराय नमः। ॐ रमार्चिताय नमः। ॐ निधये नमः। ॐ नागराजयज्ञोपवीतये नमः। ॐ स्थूलकण्ठाय नमः। ॐ स्वयंकर्त्रे नमः। ॐ सामघोषप्रियाय नमः। ॐ परस्मै नमः। ॐ स्थूलतुण्डाय नमः। ॐ अग्रण्यै नमः। ॐ धीराय नमः। ॐ वागीशाय नमः। ॐ सिद्धिदायकाय नमः। ॐ दूर्वाबिल्वप्रियाय नमः। ॐ अव्यक्तमूर्तये नमः। ॐ अद्भुतमूर्तिमते नमः। ॐ शैलेन्द्रतन्दोत्सङ्गखेलनोत्सुकमानसाय नमः। ॐ स्वलावण्यसुधासारजितमन्मथविग्रहाय नमः। ॐ समस्तजगदाधाराय नमः। ॐ मायिने नमः। ॐ मूषकवाहनाय नमः। ॐ हृष्टाय नमः। ॐ तुष्टाय नमः। ॐ प्रसन्नात्मने नमः। ॐ सर्वसिद्धिप्रदायकाय नमः। इति श्रीविघ्नेश्वरशतनामावलिः समाप्तः।
श्री गणेश पंचरत्नम। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। न तेतरातिभीकरं नवोदितार्कभास्वरं न मत्सुरारिनिर्जरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्कृतं नमस्कृतं नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं हृदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततं चिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूति मभ्युपैति स्योचिरात्।